मंगलाचरणम्। ओम सहनाववतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ओम शांति शांति शांतिः। नत्वा सरस्वतीं देवीं शुद्धां गुण्यां करोम्यहम् पाणिनीयप्रवेशाय लघुसिद्धान्तकौमुदीं हल संधि नाम व्यंजन संधि प्रकरणे अस्माभिः सर्वप्रथमतया यत् प्राथम्येन कार्यं क्रियते तदस्ति जष्ट्वं। तस्य कृते एकं सूत्रं पूर्वमेव पठितम्, अद्य पुनः आगमिष्यति। झलां जशोन्ते नाम किं? यदि पदस्य अन्ते किमपि पदं स्यात्, तस्य अन्ते यदि झल् वर्णः भवति चेत् तस्य साक्षात् वर्गस्य तृतीयाक्षरं कर्तव्यं, जष्ट्वं कर्तव्यम् इति सरलम् आसीत्। तदनन्तरं तस्य पदस्य अग्रे यदि कठोरव्यञ्जनमस्ति, खरि खर् प्रत्याहारेण कठोर व्यञ्जनं निर्दिश्यते। यदि तद्भवति चेत् चर्त्वं कर्तव्यं। तस्य कृतेपि सूत्रम् आगमिष्यति अस्मिन्नेव प्रकरणे, तत् पठिष्यामः। तदनन्तरं वस्तुतः लघुसिद्धान्तकौमुदौ यत् प्रथमं सूत्रं वर्तते तदपि अस्माभिः दृष्टं, स्तोः श्चुनाश्चुः इति। तस्य अर्थः सकारतवर्गस्य योगः यदि षकार च वर्गाभ्यां योगे भवति तदा आदेशत्वेन किं विधीयते? श्चुत्वं। श्चुत्वं नाम किं? शकारः तथा च वर्गः कस्य स्थाने भवति इति चेत् सकारतवर्गयोः। कः आदेशरूपेण भवति इति चेत् श्चुत्वम् आदेशरूपेण भवति। श्चुत्वं नाम किं? शकार प्लस च छ ज झ ञ क्रमेण भवति। अधुना तस्यापि अपवादात्मकम् एकं सूत्रम् अस्माभिः पठितं, शात्। शात् इति सूत्रस्य सरलः अर्थः, शात् नाम शकारात् परे तवर्ग यदि भवति चेत् तदा श्चुत्वं न इति सरलः अर्थः। श्चुत्वं न भवति। कदा? शकारः अस्ति, शकारात् परे तवर्गस्थ कश्चन वर्णः। उदाहरणं किम् आसीत्? विश् प्लस् नः, तत्र शकारः अस्ति, शकारात् अनन्तरं नकारः, तत्र किं न भवति? श्चुत्वं न भवति। वस्तुतः नकारस्य च छ ज झ ञ इति सूत्रेण इति क्रमेण ञ प्राप्तः आसीत् स्तोहोश्चुनाश्चुः इति सूत्रेण, किन्तु तस्य अपवादात्मकम् इदं सूत्रं वर्तते। शकारात् परे यदि नकारः अस्ति चेत् तत्र श्चुत्वं न भवति इति तत्र श्चुत्वप्रकरणं समाप्तं। ततः अनन्तरम् अग्रिमं सूत्रम् अस्माभिः पठितं, तदासीत् ष्टुनाष्टुः। तस्य कः अर्थः? समानमेव अर्थः, किञ्चित् भेदः। सकारतवर्गयोः षकार टु वर्गाभ्यां योगे एवं अर्थः कर्तुं शक्यते। सकारतवर्गयोः षकार टवर्गाभ्यां योगे षकार टवर्गौ स्तः इति अर्थं कर्तुं शक्यते। अस्तु, पुनः एतस्मिन् विषये दर्शयामि। एतत् पठितं जष्ट्वं प्रथमतया, ततः चर्त्वमपि अस्माभिः पठितं। क्रमेण स्तोहोश्चुनाश्चुः इति लघुसिद्धान्तकौमुद्याम् इदं सूत्रं 62 क्रमाङ्कः, ततः 63 शात् एतदपि पठितं। ष्टुनाष्टुः इत्येषाम् उदाहरणानि अपि अस्माभिः पठितानि। रामः षष्ठः, सकारः वस्तुतः स्वीकर्तव्यः सन्धिकरणवेलायां। रामस् षष्ठः, तत्र किं भवति? रामश्षष्ठः, सकारस्य मूर्धन्यषकारादेशः भवति अनेन सूत्रेण। अस्य सरलार्थः कथं कर्तव्यः? सकारतवर्गयोः षकार टवर्गाभ्यां योगे
षकार टवर्गौ स्तः यथा प्रथमस्य सूत्रस्य अर्थः कृतः तथैव अत्रापि कर्तुं शक्यते। उदाहरणं अपरम् उदाहरणमस्ति रामस्टीकते। सकारस्य किं भवति? सकारस्य षकारः भवति। रामष्टीकते। पेष्टा अत्र षकारतवर्गस्य योगः वर्तते। परिवर्तनं कुत्र भवति तत्तु सर्वदा स्मर्तव्यम्। अग्रे स्यात् पृष्ठे स्यात् सा समस्या नास्ति। संयोगः यदि अस्ति चेत् सर्वदा सकारतवर्गस्य परिवर्तनं भवति। तकारस्य कस्मिन् वर्गे? ट वर्गे परिवर्तनं भवति इति कृत्वा अस्य टा इत्यस्य टा इति भवति पेष्टा। तत् प्लस् टीका तत् इत्यस्य टकारः भवति तट्टीका। चक्रिन् प्लस् ढौकसे तत्र चक्रिन् ढौकसे इति मूर्धन्य आदेशः भवति। अस्तु, एतत् सर्वम् अस्माभिः पठितमासीत्। अधुना ष्टुत्वसन्धेः अपि अपवादात्मकं सूत्रद्वयमस्ति। प्रथमं सूत्रमस्ति, पठामः। न पदान्ताट् टोरणाम् इति। अधुना सूत्रस्य अर्थः अपि भवन्तः कर्तुं शक्नुवन्ति। प्रतिदिनं पारायणं तु भवन्तः कुर्वन्ति एव। पश्यन्तु सूत्रार्थम्। अधुना लघुसिद्धान्तकौमुदौ एवं दत्तः। कः अर्थः? पदान्तात् परस्य अनामः स्तोः ष्टुः न स्यात्। अत्र ष्टुः न स्यात् नाम किं? ष्टुत्व आदेशः न भवेत्। किन्तु किं किम् उक्तं, किं किं तत्र कंडीशन किं किम् आसीत्? उच्यते पदान्तटवर्ग यदि वर्तते, यदि कस्मिंश्चित् पदे यदि अन्ते टकारः अथवा टवर्गस्थ कश्चन वर्णः भवति, तस्य पुरतः सकार तथा तवर्गः यदि आगच्छति, किन्तु तस्मिन् तवर्गे अपि नाम इति शब्दः न स्यात्। नाम शब्दं विहाय तत्र कश्चन अपि सकारः कश्चन अपि तवर्गस्थवर्णः आगच्छति चेत् तत्र ष्टुत्वं न। अवगतं सूत्रार्थम्? अधुना सूत्रे अनेन बोधयामि उदाहरणेन। अनामिति शब्दस्य तत्र किञ्चित् लिखितं मया। नामभिन्न तवर्गस्य ष्टुत्वं न इति वक्तव्यं। नामभिन्न, नाम शब्द वस्तुतः नाम शब्दे नकारः अस्ति। नकार कुत्र आगच्छति? तवर्गे आगच्छति। किन्तु एतत् नाम शब्दं विहाय अन्ये केऽपि शब्दाः यस्य अग्रे तवर्गस्थ कश्चन वर्णः भवति इति अर्थः। उदाहरणं किं वदामि? प्रथमम् उदाहरणं षट् प्लस् सन्तः। षट् प्लस् सन्तः इति उदाहरणम्। अधुना एतत् सूत्रम् अत्र घटयामः। षट् इति पदमस्ति। तत्र षट् षट् इति सर्वत्र बहुवचने अयं शब्दः प्रचलति। तत्र पदसंज्ञा तस्य अस्ति। सुबन्तादीनां तत्र लोपः यद्यपि अभूत् तथापि पदसंज्ञा तु अस्ति एव। पदान्त शब्दः, तस्य अन्ते टकारः अस्ति वा? टवर्गस्थ कश्चन वर्णः अस्ति वा? अस्ति खलु? अस्ति। षट् इति टकारः अस्ति। टकारात् परं सकारः अथवा तवर्गस्थ कश्चन वर्णः अस्ति वा? तद्द्रष्टव्यं। तवर्गस्थवर्णः अस्ति वा? तवर्गस्थ तु नास्ति, किन्तु सकारः तु अस्ति। सकारः अस्ति। तस्मिन् सकारे नाम इति शब्दः अस्ति वा? नामशब्दरहितम् इदं सन्तः इति पदं खलु? अधुना किं भविष्यति? तस्य
टवर्गस्य तथा सवर्गस्य यद्यपि संयोगः वर्तते ष्टुनाष्टुः इत्यनेन यद्यपि ष्टुत्वं प्राप्नोति किन्तु अनेन सूत्रेण न पदान्तात् टोरणाम् इति सूत्रेण तत्र किं न भवति, तत्र ष्टुत्वं न भवति। ष्टुत्वं न भविष्यति, सरलमस्ति। अनेन ष्टुत्वं वार्यते, ष्टुत्वं न भवेत् इति अर्थः। ष्टुत्वं न स्यात् इति अर्थः। चेत् किं किं भविष्यति, पश्यन्तु। तस्य पदस्य अन्ते टकारः वर्तते, यदा कदापि पदस्य अन्ते झल् वर्तते तस्य सर्वप्रथमतया किं कर्तव्यं, जष्ट्वं कर्तव्यं। जष्ट्वं षट् इति अभूत्। अधुना षट् इति करणानन्तरं तस्य अग्रे कठोरव्यञ्जनम् अस्ति वा तद् द्रष्टव्यं। कठोरव्यञ्जनम् अस्ति चेत् किं भविष्यति, पुनः चर्त्वं भविष्यति। चेत् तत्र पुनः चर्त्वं कृतं। चर्त्वे कृते सति ष्टुनाष्टुः प्राप्नोति। ष्टुनाष्टु प्राप्ते सति इदं सूत्रम् आगच्छति, वदति न पदस्य अन्ते यदि टवर्गस्थ कश्चन वर्णः अस्ति तस्य अनन्तरं यदि सकारः अथवा तवर्गस्थ कश्चन वर्णः आगच्छति तदा तत्र ष्टुत्वं न स्यात् इति अर्थः। ष्टुत्वं न भविष्यति इति कृत्वा किं, षट् सन्तः तथैव अवशिष्यते इति प्रथमम् उदाहरणम्। अधुना अत्र विपरीतं किमपि आगतम्। द्वितीयम् उदाहरणं किमस्ति लघुसिद्धान्तकौमुदौ? अरे षण्णां षण्वति हि तदस्ति वा? उदाहरणं षण्णां षट् ते इति द्वितीयम् उदाहरणं। षट् प्लस् ते। ओके, सॉरी नास्ति, समस्या नास्ति। षट् प्लस् ते इति उदाहरणं। तत्र किं, तत्रापि टकारः तथा तवर्गस्य संयोगः तु अस्ति खलु। यदा यदा टवर्गस्य तथा तवर्गस्य संयोगः भवति तदा सामान्यत्वेन किं सूत्रं प्रवृत्तं भवति, ष्टुनाष्टुः इति सूत्रं। तत् सूत्रं किं वदति, षकारटवर्गयोः, क्षम्यतां, सकारटवर्गयोः षकारटवर्गाभ्यां योगे षकारटवर्गौ स्तः। नाम किं, सकारटवर्गस्य संयोगः यदि षकारटवर्गाभ्यां योगे भवति तदा तत्र ष्टुत्वं प्राप्नोति। किन्तु तस्य अपवादात्मकम् इदं सूत्रं किं वदति, यदि पदस्य अन्ते टकारः वर्तते अथवा टवर्गस्थ कश्चन वर्णः भवति तस्य अनन्तरं यदि सकारः आगच्छति, अत्र सकारः नास्ति, अस्तु, यदा तु नाम तु वर्गः आगच्छति, तु वर्गस्थ कश्चन वर्णः, किन्तु तस्मिन् तु वर्गे नाम शब्दरहितम् अन्यत् किमपि पदम् आगच्छति चेत् वरम् इति तैः उक्तम्। अनाम् इति पदं किमर्थं स्थापितं तस्य कृते उदाहरणं ते प्रदास्यन्ति। अस्तु, अत्र तकारः तवर्गस्थः वर्णः अस्ति, कुत्र, ते इत्यत्र। अत्र ते इत्यत्र तवर्गः अपि अस्ति इति कृत्वा तत्र किं न कर्तव्यं, ष्टुत्वं न कर्तव्यम् इति अर्थः। चेत् तत्र किं रूपं, षट् ते तथैव अवशिष्यते। ते इत्यस्य टे इति न भवति, षट् ते इति वक्तव्यम्। अस्तु, ष्टुत्वनिषेधः तदेव उक्तम् एतेषु उदाहरणद्वयेषु। अस्तु, सूत्रे अधुना एकम् एकं पदं तैः स्थापितं, किं, पदान्तात् अथवा टोः इति पदं तैः स्थापितं। तत्र पदान्तात् इति किमर्थं स्थापितं, केवलम् एवं वक्तव्यं, टवर्गात् परस्य
अनामः स्तोः ष्टुत्वं न इति वक्तव्यं। पदान्तात् इति पदं किमर्थं स्यात् इति प्रश्नः। अधुना तस्य समाधानं क्रियते। यदि पदान्तात् नाम पदान्त एव टवर्गः स्यात् इति न उच्यते चेत् किं भविष्यति? तत्र मया पूर्वमेव उक्तं, पदसंज्ञा कस्य भवति? सुप्तिङन्तं पदं। सुप् तथा तिङ् प्रत्ययः यस्य अन्ते भवति, नाम किं? रामः रामौ रामः, अत्र सुबन्तप्रत्ययाः भवन्ति। गच्छति गच्छतः गच्छन्ति इत्यत्र तीतः अन्ति इत्यादयः तिङन्तप्रत्ययाः भवन्ति। यदा तैः प्रत्ययैः सह रूपं भवति चेत् तस्य पदसंज्ञा। अधुना इट् इति धातु इट् स्तुतौ, तस्य आत्मनेपदी प्रत्ययः आगच्छति ते प्रत्ययः यदा उपयुज्यते तेन सह तदा एव तस्य पदसंज्ञा भविष्यति इट्टे इति सम्पूर्णस्य पदस्य। किन्तु यदा तत् सेपरेट् अस्ति, इट् इति पदान्त नास्ति, कस्मात्? तेन सह इतोपि प्रत्ययः ऐड् न कृतः खलु। अधुना ईड् इति शब्दः अस्ति, तस्य अन्ते टवर्गस्थ डकारः अपि अस्ति, किन्तु तस्य पदसंज्ञा नास्ति। यदि एवम् उच्यते पदान्त इति पदं सूत्रे न स्थाप्यते चेत् किं भविष्यति? टवर्गात् परस्य अनामः स्तोः ष्टुत्वं न स्यात्, नाम अत्रापि ष्टुत्वं न भविष्यति। न भवति चेत् इट्टे इति रूपमेव न साध्यते, किन्तु वस्तुतः इट्टे इति रूपम् आवश्यकम्। इट्टे इति रूपसाधनार्थं तत्र पदान्तात् इति रूपम् ऐड् कृतं। यत्र यत्र पदान्तवर्ग शब्दः अस्ति तस्य शब्दस्य अन्ते यदि टवर्गस्थ कश्चन वर्णः अस्ति चेद् एव तत्र ष्टुत्वं न। अत्र तु पदान्तः अयं शब्दः नास्ति इति कृत्वा तत्र तु स्तोः ष्टुनाष्टुः इति सूत्रेण ष्टुत्वं भविष्यति इति अर्थः। अवगतम् एतत्? पुनः वदामि वा? वदामि या अवगतम्? पुनः वदतु प्लीज। पदान्तात् टवर्गात्, टवर्ग का क्या विशेषण उन्होंने यूज किया? पदान्त। टवर्ग होना चाहिए, लेकिन वो कैसा होना चाहिए? पदान्त होना चाहिए, उसकी पद संज्ञा होनी चाहिए। ठीक है, हम पदान्त ये पद ही सूत्र में नहीं रखते, केवल टवर्गात् परस्य, तो टवर्ग पदान्त स्यात् अथवा न स्यात् ऐसा कर दो। ऐसा करके पूर्व पक्षी शंका लेता है, तो उसका समाधान ऐसा करता है, हमें इष्ट रूप कौन सा है? इष्ट रूप है इट्टे। इट्टे इति साधु रूप है ना? तो वो रूप यदि उसकी सिद्धि करनी है तो हमें पदांत ए शब्द आवश्यक ही है। यदि पदांत नहीं बोलते, केवल टवर्ग, यदि केवल टवर्गात् परस्य स्तोः ष्टुत्वं न इति उच्यते चेत अत्र अपदांत, मैं थोड़ा अ लगा करके प्रयोग कर रहा हूँ, अपदांत यहाँ ट वर्ग मिल गया हमें, ठीक है, उसके आगे त भी है, तो इसका क्या अर्थ होने लगेगा? त वर्ग के आगे यदि सकार है या त वर्गस्थ कश्चन वर्ण है तो वहाँ ष्टुत्व नहीं करेंगे, ऐसा सूत्र का अर्थ हो जाएगा। तो यहाँ भी क्या होगा? ष्टुत्व निषेध हो जाएगा। मतलब ते जैसा है वैसा ही रहेगा, लेकिन वैसा ही नहीं रहना चाहिए, है कि नहीं? हमें तो इट्टे ऐसा जो इष्ट रूप है उसकी सिद्धि करनी है। उसकी सिद्धि कब होगी? जब सूत्र में हम पदांत ऐसा पद रखेंगे। पदांत ऐसा पद रखने से यहाँ जो ष्टुत्व निषेध प्राप्त था यहाँ वो नहीं होगा। जब ष्टुत्व निषेध नहीं होगा तो क्या हो जाएगा? ष्टुत्व ही होगा। ष्टुत्व होगा तो क्या? ते की जगह है क्रम से
ट वर्ग होता है तो इट्टे ऐसा रूप बन जाएगा। थोड़ा सा ज़्यादा स्ट्रेस देना पड़ता है तो आ जाएगा, समझ में आ जाएगा, सिंपल है। ठीक है, अधुना पुनः तत्र एकं पदं तैः स्थापितं, तस्मिन् विषये किञ्चित् पश्यामः। हाँ, टोः सूत्रं किं वदति? ष्टोः क्षम्यतां, ष्टुनाष्टुः, ष्टुनाष्टुः इति उक्तं। तत्र टोः इति पदं तैः उपयुक्तं। टोः इत्यस्य कः अर्थः? टवर्गस्य। तत्र टोः इति पदं किमर्थं स्थापितं? सकार तवर्गस्य योगः षकार टवर्गाभ्यां सह इति उक्तं खलु। टवर्ग ऐसा पद क्यों रख रहे हो आप? टोः किम उच्यते? यदि टोः इति पदं सूत्रे न स्थाप्यते चेत् किं? पुनः सूत्रम् एकवारं पश्यन्तु। न पदान्तात् टोः अनाम्। अत्र किं पदम् उपयुक्तं? टोः। टोः इति पदं तैः उपयुक्तं। तस्य अर्थः कः? टवर्गात् अथवा टवर्गस्य इति कर्तुं शक्यते। टवर्गात् टवर्गस्य संयोगः यदि सकार तवर्गाभ्याम् अस्ति चेत् तत्र किं न भवति? ष्टुत्वं न भवति। अस्तु, तत्र टवर्गात् इति पदम् एव निष्कासयामः। केवलं पदान्तात् सकारतवर्गयोः ष्टुत्वं न एवमेव सूत्रं क्रियते चेत् किम्? अनिष्टरूपं भविष्यति। किम् उदाहरणं? सर्पेष् प्लस् तमम्। अत्र सर्पिष् इति पदान्तशब्दः वर्तते। पदान्तशब्दः अस्ति, किन्तु अस्माभिः टोः इति न उच्यते चेत् अत्रापि किं भविष्यति? ष्टुत्वं प्राप्नोति। उदाहरणं सर्पेष् प्लस् तमम् इति उदाहरणं। तत्र टवर्ग इति पदं न स्थाप्यते चेत् अत्रापि ष्टुत्वम् अथवा ष्टुत्वनिषेधः भविष्यति। कथं? पदान्तात् किमपि पदान्तशब्दः स्यात्। सर्पिष् इति पदान्तशब्दः अस्ति, तस्य अनन्तरं यदि सकार अथवा तवर्गः अस्ति चेत् किं न भवति? ष्टुत्वं न भवति। नाम किम्? अत्र वस्तुतः ष्टुत्वं प्राप्तं केन? ष्टुनाष्टुः इति सूत्रेण। किन्तु यदि तत्र पदान्त टवर्ग इति पदं सूत्रे न स्थाप्यते, टोः इति न उच्यते चेत् अत्र किं भविष्यति? पदान्तशब्दः अस्ति, तस्य पुरतः तकारः अस्ति, ष्टुत्वं यत् प्राप्तं तस्य निषेधः भविष्यति अत्रापि। किन्तु तद् निषेधः तु न इष्टम् इति कृत्वा पदं स्थापितं टोः। टवर्ग एव स्यात्, पदान्त टवर्ग स्यात्, कोऽपि शब्दः न। तत्र शब्दः स्यात्, तस्य पदसंज्ञा स्यात्, पदसंज्ञायाः अन्ते टवर्गस्थ कश्चन वर्णः स्यात् इति कण्डीशन्। अत्र तु टवर्गस्थ कश्चन वर्णः नास्ति इति कृत्वा अत्र किं कर्तव्यं? ष्टुत्वम् एव कर्तव्यम्। हिंदी भाषया पुनः वदामि। इस सूत्र में न पदांता टोह अनाम ऐसा पद उन्होंने रखा, टोह। तो उन्होंने टोह इसका विशेषण पदांतात ऐसा किया, तो बोलते हैं पदांतात ऐसा ही रखिएगा, आपको टोह नाम ट वर्ग का योग होना चाहिए, ऐसा क्यों बोल रहे हो? कोई भी पदांत शब्द होगा तो ष्टुत्व निषेध कर दीजिएगा, आपको क्या समस्या है? बोलते हैं यदि हम कोई भी वर्ण के साथ ष्टुत्व निषेध कर दे तो हमारी जो इष्ट रूप की सिद्धि करनी है वो नहीं होगी, है कि नहीं? जैसे कि उदाहरण उन्होंने दिया सर्पीश, ऐसा पदांत शब्द है सर्पीश, उसके अंत में ट वर्ग है ही नहीं, है कि नहीं? यदि पद के अंत में ट वर्ग ऐसा नहीं रखते तो हमारा जो सर्पिष्टमम ऐसा जो रूप हमें सिद्ध करना है वो रूप सिद्ध नहीं होगा। क्यों? पदांत शब्द के आगे यदि सकार त वर्ग आ जाएगा तो वह इस सूत्र से न पदांतात
अनाम ऐसा ही कहने से वह ष्टुत्व निषेध हो जाएगा। उस ष्टुत्व निषेध हमें इष्ट नहीं है, इसलिए हम पद ऐड कर रहे हैं, वो है तो हो, मतलब वह ट वर्ग होना ही चाहिए, पदांत शब्द होना चाहिए, पद के अंत में ट वर्ग का कोई ना कोई वर्ण हमेशा होना ही चाहिए, तब ही जाकर के क्या होगा, निषेध होगा। यदि ट वर्ग नहीं है तो ऑब्वियसली दूसरा ष्टुत्व हो जाएगा। तो क्या हो जाएगा इससे, यहाँ वस्तुतः सर्पिश पदांत शब्द मिला, वहाँ ट वर्ग नहीं है, जहाँ जहाँ ट वर्ग नहीं है वहाँ क्या होगा, ष्टुत्व जो ऑब्वियस है वो तो हो जाएगा। तो क्या बनेगा, रूपम सर्पिष्टमम। उसका क्या अर्थ है, उत्तमम घृतम, जो बहुत अच्छा घी है उसको बोलते हैं सर्पिष्टमम। अस्तु, अधुना पुनः सर्पिष इत्यस्य पदसंज्ञा इत्यादिकम् अत्र नावश्यकं, तत् सुबन्तप्रकरणे पठिष्यामि। इतोपि एकं विशेषणं वार्तिकम् अस्ति अधुना। तत्र अनाम् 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 इति उक्तं, नः पदान्ताट्टोः अनाम्, नाम तत्र तवर्गः भवेत्, तवर्गस्य संयोगः भवेत्, किन्तु तत्र नाम शब्द न स्यात् इति किमर्थम् उक्तं, तस्य कृते एतद्वार्तिकं वस्तुतः तस्यापि उदाहरणं मया दातव्यम् आसीत्। अस्तु, अत्र दास्यामि। ओके, अत्र तस्य सूत्रस्य अर्थं घटयामः। प्रथमतया तत्र किम् उच्यते, षट् प्लस् नाम। अधुना ष्टुत्व निषेधार्थं किं सूत्रं प्रयुक्तं, न पदान्तात् टोः अनाम् इति उक्तं। यदि तत्र केवलम् एवम् उच्यते, न पदान्तात् टोः ष्टुत्वं न स्यात् इति उच्यते, अनाम् इति पदं न योज्यते चेत् किं भविष्यति चेत्, षट् प्लस् नाम, अयं नाम कस्मिन् वर्गे आगच्छति, नकारः तवर्गे आगच्छति खलु। सो षट् इति पदान्त वर्तते, पदस्य अन्ते टकारः अपि अस्ति, तस्य अनन्तरं सकारः नास्ति, किन्तु तवर्गस्य नकारः अस्ति। अत्रापि किं भविष्यति, ष्टुत्वनिषेधः भविष्यति, किन्तु अस्माभिः ष्टुत्वनिषेधः अत्र न इष्यते, वयं न इच्छामः। ष्टुत्वं तु भवेदेव अस्मिन् उदाहरणे, कस्मात् षण्णाम् इति रूपम् अस्माभिः साधनीयम् इति कृत्वा पाणिनिवर्यः किं पदं स्थापितवान्, अनाम्, नामशब्दरहितं यदि तवर्गः अस्ति इति उक्तं पाणिनिवर्येण। पाणिनिवर्येण केवलं नाम रहित तवर्ग इति कथितम्, अनाम् इति कथितं, किन्तु वार्तिककारः वदति न, अनाम तु भवति एव, किन्तु तत्र नवति इति पदमपि ऐड् कुर्वन्तु, नगरी इति पदमपि ऐड् कुर्वन्तु इति। अनाम नवति नगरीणाम् इति वाच्यं कथं वक्तव्यं सूत्रम्, अनेन सहितं वक्तव्यम्, अनाम नवति नगरीणाम् इति वाच्यम्। अर्थः अवगतः। वार्तिककार कह रहे हैं आपने जो नाम ऐसा शब्द ऐड किया ना, उतना सफिशिएंट नहीं है, उसमें आप ये दो शब्द भी ऐड कर दीजिएगा। कौन सा, नवति ये भी ऐड करिएगा, नगरी ये शब्द भी ऐड करिएगा, तो पूरा सूत्र क्या बन जाएगा, कहाँ ष्टुत्व निषेध होगा। तो बोलते हैं पदांत ट वर्ग यदि है, उसके बाद सकार त वर्ग तो होना चाहिए, लेकिन त वर्ग के अंत में नकार तो आ जाता है ना, लेकिन नकार जिसके आदि में है उनमें भी नाम इति पद को छोड़ करके, नवति इस पद को छोड़ करके, नगरी इन पद को छोड़ के अन्य जगहों पे क्या होगा, ष्टुत्व निषेध होगा। लेकिन यदि नाम पद आ जाता है तो वह ष्टुत्वम ही होगा। नवति यदि शब्द आता है तो वह ष्टुत्व ही होगा, नगरी ये शब्द आता है तो वह ष्टुत्व ही होगा। क्यों, ऐसा सब जगहों पर ऐड करना है, अनाम, अनवति, अनगरी, ऐसा करके सूत्र पढ़ना है। ये भी सरल है, उदाहरण से क्लियर हो जाएगा। वार्तिककारः किं वदति,
नाम इति पदं भवद्भिः सूत्रे स्थापितं। नामशब्देन सह नवति इति पदमपि ऐड् कुर्वन्तु, नगरी इति पदम् अपि ग्राह्यः इति वदन्तु। तेन किं भविष्यति? षट् अधिक नवतिः, नवतिः इति वक्तव्यं। वस्तुतः विसर्गः मया त्यक्तः। अस्तु, नवतिः नाम 90, 90। षट् नाम 6, करेक्ट्। सो पदस्य अन्ते टकारः अपि अस्ति, पदान्त इति अपि तस्य संज्ञा। तत्र यदि नवति इति वार्तिककारेण न उच्यते चेत्, वार्तिककारैः नवति नगरी इति पदं न स्थाप्यते चेत् किं भविष्यति? न इति तवर्गे आगच्छति। यदि टवर्गस्य पुरतः, पदान्त टवर्गस्य पुरतः यदि तवर्गः आगच्छति चेत् न पदान्ता टोरणाम् इति सूत्रेण ष्टुत्वनिषेधः भवति इति कृत्वा वार्तिककारः किं भवति? अस्तु, तत्र तवर्गः स्यात्, किन्तु तत्र नवति यदि पदम् आगच्छति चेत् तत्र ष्टुत्वम् एव कर्तव्यम् इति अर्थः। चेत् तत्र नकारस्य ष्टुत्वं क्रियते चेत् किं भविष्यति? पञ्चमः वर्णः टवर्गस्य पञ्चमः कः? ट, ठ, ड, ढ, ण, षण्णवति इति रूपं भवति। षट् अणवति इति रूपं भविष्यति। अनन्तरं तस्य टकारस्य अपि णत्वं भवति एव। षण्णवति इति रूपम् अनेन साध्यते। तथैव षट् नगर्यः, नगरी इति एकवचनं, नगर्यः इति बहुवचनं। नदी, नद्यौ, नद्यः, तथा नगरी, नगर्यौ, नगरी, नगर्यौ, नगर्यः इति बहुवचनं, क्षम्यताम्। षट्, तत्रापि पदान्त टवर्गस्थ कश्चन वर्णः अस्ति। षट् पदान्त अपि अस्ति, टवर्गस्थ एकः टकारः अपि तत्र अस्ति। तस्य अनन्तरं सकार तवर्गः अस्ति वा? तवर्गस्थ नकारः आगच्छति। किन्तु वार्तिककारः किं वदति? यदि नगरी शब्द वस्तुतः अस्ति चेत् तत्र ष्टुत्वनिषेधः न कर्तव्यः। वस्तुतः अवगतं वाक्यं वक्तुं यहाँ क्या बताया उन्होंने? पहले ष्टुनाष्टु बताया। ष्टुनाष्टु से क्या होता है? ष्टुत्व आदेश होता है, ठीक है। उसका निषेध कौन से सूत्र से होता है? न पदांता टोरणाम, इससे उसका निषेध हो जाता है। लेकिन ये वार्तिककार क्या बोलते हैं? अनाम नवति नगरीणाम इति वाच्यम, मतलब ष्टुत्व निषेध जो प्राप्त होता है ना, उसका निषेध हो जाता है। मतलब क्या? फिर से ष्टुत्व हो जाएगा। ष्टुत्व निषेध का भी ये निषेध करता है, मतलब ष्टुत्व आदेश करना है। उससे क्या हो जाएगा? षण्णगर्यः इति। ठीक है, थोड़ा और एक टॉपिक बाकी है इसका, वो क्लियर कर लेते हैं। ठीक है, अगला एक दूसरा अपवाद करने वाला सूत्र है। किसका अपवाद? ष्टुत्व संधि का अपवाद करेगा ये सूत्र। बहुत सिंपल है, सरल है, ये समाप्त कर सकते हैं। अस्तु, तोः शी इति सूत्रम्। सूत्रक्रमाङ्कः भवन्तः यदि पश्यन्ति 340 इति सूत्रक्रमाङ्कः। न पदान्ताट्टोरणाम् इति 240, 240, इदं 340। ओके, किं सूत्रार्थः कथं कर्तव्यः? ष्टुत्वं न इति वक्तव्यम्। अत्र एवं कथम् अभूत्? अस्तु, ष्टुत्वनिषेधः अनेन क्रियते। कदा ष्टुत्वनिषेधः भवति? तोः शी परे सति ष्टुत्वं न। तवर्गस्य परे यदि मूर्धन्यषकारः वर्तते चेत् तत्र ष्टुत्वं न कर्तव्यं, नाम ष्टुत्वनिषेधः भवति। सरल अर्थः एवं कृतः मया। तवर्गात्, तवर्गस्य परे यदि षकारः वर्तते चेत् तत्र किं न भवति? ष्टुत्वं न भवति। उदाहरणं किं? सन् प्लस् षष्ठः, सन् प्लस् षष्ठः। सन् इति शब्दः, तस्य अन्ते तवर्गस्थनकारः अस्ति। तवर्गात् इति उक्तं खलु। यदि सन् इत्यस्मिन् शब्दे नकारः अस्ति, यः तवर्गे इन्क्लूड् भवति।
तस्य अनन्तरं यदि मूर्धन्यषकारः वर्तते चेत् ष्टुनाष्टुः इति सूत्रेण किं प्राप्तमासीत्? ष्टुत्वं प्राप्तम् आसीत्। ष्टुनाष्टु इति सूत्रेण तस्य इदं सूत्रं किं करोति? तोः षि इति सूत्रं तस्य निषेधं करोति। ष्टुत्वनिषेधः भवति। यदा ष्टुत्वं न करणीयं तदा संषष्ठः तथैव अवशिष्यते। नकारस्य स्थाने मूर्धन्यणकारः प्राप्तः आसीत्, तस्य निषेधः तोहोषि इति सूत्रेण क्रियते। तोषि इति सूत्रेण सरलमस्ति, अधिकं क्लिष्टं नास्ति एतत् सूत्रम्। अवगतम्? इस सूत्र का अर्थ है ष्टुनाष्टु क्या बोलता है? सकार त वर्ग का संयोग यदि शकार ट वर्ग के साथ होता है ष्टुत्व हो जाएगा, है कि नहीं? ष्टुत्व प्राप्त हो। यहाँ भी ष्टुत्व प्राप्त है। क्यों? ष्टुनाष्टु क्या बोलता है? सकार तथा त वर्ग का संयोग यदि शकार और ट वर्ग के साथ होता है तो वह ष्टुत्व हो जाना चाहिए। ऐसा सरल सरल सामान्य अर्थ है। लेकिन यहाँ एक विशेष सूत्र पाणिनि जी ने बोल दिया, तो हो शी। उसका अर्थ है त वर्ग के आगे यहाँ विशेषत्वेन उक्तमः शी इति कथनेन परनिमित्तं। सर्वदा यदि परे यदि शकारः अस्ति, त वर्ग के आगे यदि शकार है तो वहाँ ष्टुत्व नहीं करेंगे, ष्टुत्व नहीं होगा। ष्टुत्व नहीं होगा मतलब क्या होगा? ष्टुत्व का निषेध होगा। ष्टुत्व नहीं होगा तो जैसा है वैसा ही रहेगा, संषष्टः, है ना? ठीक है, इतना ही आज रखते हैं। आप इसका ज़रा अभ्यास करिएगा। लघु सिद्धांत यदि पास में है तो उन शब्दों के अर्थ देख लेते एक बार, उन सारे शब्दों के। ठीक है? हाँ, षट संतः। हाँ, संतः मतलब क्या? तो बोलते हैं जो महात्मा लोग हैं। वो कितने हैं? षट, 6 महात्मा लोग, ऐसा उन्होंने शब्द प्रयोग किया। षट्टे, वो 6 लोग हैं। ते मतलब आप सहतौते जानते हैं। सर्पिष्टमम का अर्थ देते हैं सर्पि इत्यस्य घृतम इति अर्थः, उत्तमम घृतम इति अर्थः। और क्या? षण्णवति, षण्णवति शब्द का क्या अर्थ होता है? षट अधिकाः नवति मतलब 96। संषष्टः, इसका अर्थ उन्होंने नहीं दिया। ठीक है, इसमें कुछ डाउट वगैरह है, पूछना है तो हम दूसरी मीटिंग कर भी सकते हैं, बताइएगा। पूर्णमतः वैसे जो में दूसरी मीटिंग में हाँ, समाप्त हो जाएगी। no, just little question about it. Like when we chant the sutra, like a stoho, stunastuho. So according to that visarga, should we chant sa or stoho? Like a stoho